अहोबिलेगारुडशैलमध्ये कृपावशात् कल्पितसन्निधानं लक्ष्म्या समालिङ्गितवामभागं लक्ष्मीः नृसिंहं शरणं प्रपद्ये। सभायै नमः। ऐषमः संस्कृतसप्ताहकार्यक्रमः 11 दिनाङ्कात् आरभ्य अस्माकं कलाशालायाम् अस्माभिः अनुष्ठीयते। तदनु अस्मिन् दिने अस्य कार्यक्रमस्य समापनसमारोहे वयं स्मः। अस्मिन् समापनसमारोहे अध्यक्षपदवीम् अलङ्कुर्वन्ति अस्माकम् आदर्शकार्यसमितेः अध्यक्षाः प्रोफेसर् महाविद्वांसः सत्यनारायणाचार्याः। तान् स्वागतीकर्तुम् अहम् अनुरुन्धे अस्माकं कलाशालायाः प्रांशुपालवर्यान् डॉक्टर वरदगोपालकृष्णमहाभागान्। तेषां स्वागती वाचनं करोमि। अद्य अस्माकं कलाशालाद्वारा संस्कृत सप्ताह महोत्सव समापन सत्र महोत्सवः प्रचलिष्यति। एतस्मिन् सन्दर्भे अस्माकं प्रार्थनाम् अङ्गीकृत्य आगतवन्तः अस्माकं कलाशालायाः चेर्मन् महाभागाः चतुस्शास्त्रनिष्णाताः वेदांग तत्त्वज्ञाः धर्मशास्त्र निपुणाः शिष्य संस्कृत भाषायां भारते सर्वत्र प्रचारं कर्तुं कृतप्रयत्नाः महान्तः प्रातस्मरणीयाः प्रोफेसर सत्यनारायणाचार्य महाभागेभ्यः अस्माकं कलाशाला पक्षतः आचार्याणां पक्षतः मैनेज्मेंट पक्षतः सर्वेषां पक्षतः स्वागतीवाचं कृत्वा मम जन्मं साफल्यं करोमि। धन्यवादाः। धन्यवादाः आचार्याः। इदानीं कलाशालापक्षतः सम्प्रार्थ्यन्ते अध्यक्षमहाभागाः। तेषाम् अनुग्रहभाषणाय सम्प्रार्थ्यन्ते। श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। नमः सभायै। परमवन्दनीयः अभिनन्दनीयः श्री अहोबिलमठीय आदर्श संस्कृत महाविद्यालयस्य मान्यः प्रांशुपालः डॉक्टर वरदगोपालकृष्ण महोदयः एवं च अस्माकम् अस्य आदर्श महाविद्यालयस्य सर्वेपि आचार्याः आदरणीयाः छात्राः। संस्कृत सप्ताह महोत्सव कार्यक्रमे आदौ केन्द्रीय संस्कृत विश्वविद्यालयस्य मान्यानां कुलपतिवर्याणाम् आचार्य श्रीनिवास वर्खेडी महोदयानां कृते वयं हार्दं कार्तज्ञं विज्ञापयामः। येषां नेतृत्वे एवं च मार्गदर्शने सम्प्रति संस्कृत भाषायाः प्रचुर प्रचार कार्यक्रमः प्रचलति समग्रेपि विश्वे। अतः अस्माकं महाविद्यालय परिसरेपि महता वैभवेन अयं संस्कृत सप्ताह महोत्सव कार्यक्रमः परिपालितः। उद्घाटन सत्रे महान्तः विद्वांसः रामानुजाचार्य स्वामिनः समुपस्थाय अस्मान् अनुगृहीतवन्तः। अत्र विविध दिवसेषु श्रीमद् भगवद्गीता कंठपाठ स्पर्धा, संस्कृत भाषण स्पर्धा, अंत्याक्षरी स्पर्धा, रसप्रश्न स्पर्धा, निबंध लेखन स्पर्धा, संस्कृत गान स्पर्धाश्च आयोजिताः। इदानीम् अहम् आभासपटल माध्यमेन भवतां योग प्रदर्शन कौशलमपि दृष्ट्वा अतीव आनन्दितोऽस्मि। प्रियांसः
सहकर्मिणः अस्माकम् एकं विनम्रं विनिवेदनमस्ति। इदानीं सर्वकारपक्षतः एकम् आह्वानम् आगतमस्ति। विकसित भारतवर्षस्य परिकल्पना। तत्र 47 उत्तर 200 वर्षपर्यन्तम् अस्माकं सर्वेषां सामूहिकः सहयोगः भवेत्, येन अस्माकं भारतवर्षं विश्वे विकसित राष्ट्ररूपेण सम्मानितं भवितुमर्हति। किंच समयः आसीत्, अस्माकम् आह्वानम् आसीत्, जय जवान जय किसान, तेनैव सह इदानीं जय विज्ञानम् इत्यभियोजितमस्ति। भारतीय ज्ञान परम्परायाः यद् अस्ति रहस्यं तद् इदानीम् उद्घाटितमस्ति। भारत सर्वकार पक्षतः IKS इंडियन नॉलेज सिस्टम इति स्वतन्त्ररूपेण विभागः कार्यं करोति। अस्माकं पाठ्यक्रमेपि तादृशाः विषयाः योजिताः सन्ति। इदानीं नवीन भारतवर्षे नवीन युगे अस्माकं विद्यार्थिनः नवीनां प्रेरणां प्राप्नुवन्ति। संस्कृतम् अधीत्य केवलं संस्कृत कलाशालासु अथवा क्वचित् विद्यालयेषु महाविद्यालयेषु अध्यापक पदमेव निर्वोढव्यमिति नास्ति। इदानीं संस्कृत विद्यार्थिनः समाजस्य विविध क्षेत्रेषु स्वयोग्यतां प्रतिपाद्य राष्ट्रस्य सेवां कर्तुं समर्थाः सन्ति। भवन्तः सर्वेपि जानन्ति, प्राचीन भारतवर्षे अस्माकं भारतीय ज्ञान परम्परायां एवमेव तत्र श्रुतिवाक्यं प्रसिद्धमासीत्, सा विद्या या विमुक्तये। किन्तु समयस्य परिवर्तनेन विद्यायाः महत्त्वं तत्रैव आगतमस्ति, सा विद्या या नियुक्तये। यदि नियुक्तिसुयोगः नास्ति तर्हि विद्यायाः महत्त्वं नास्ति। अतः अस्मिन् सन्दर्भे वयं ये अध्यापकाः अस्माकम् उत्तरदायित्वम्, अस्माकं छात्राः तथैव प्रेरिताः भवेयुः, तेषां योग्यताः तथैव सम्पादिताः भवेयुः। अस्माकं छात्राः न केवलं संस्कृते अपि तु आधुनिक विज्ञाने, आङ्ग्लभाषायां, संगणक विद्यायां तथा ते सुशिक्षिताः भवेयुः, येन समयस्य यद् आह्वानमस्ति स्वयोग्यतां प्रतिपादयेयुः। अतः अस्माकं पाठ्यक्रमे एते विषयाः योजिताः सन्ति। अतः संस्कृत सप्ताह महोत्सव अवसरे वयं छात्राणां कृते अहं सन्देशं दत्तवन्तः यद् इदानीमपि संस्कृत भाषा साहित्यस्य प्राचीनानां शास्त्राणां च भारतीय ज्ञान परम्परायां सुमहती भूमिका वर्तते। भवन्तः सर्वे जानन्ति, यदा द्वितीय चन्द्रयानं प्रेषितमासीत् तदवसरे महान्तः वैज्ञानिकाः डॉक्टर ए सोमनाथ महोदयाः उद्बोधितवन्तः, चन्द्रयानस्य प्रेषणात् प्राक् प्राचीन ग्रन्थानां परिशीलनं कृत्वा चन्द्रस्य गतिविधिविषये अस्माभिः ज्ञानम् अर्जितमिति। अतः न केवलं तत्, भवन्तः इदानीम् एतद् ज्ञात्वा आनन्दिताः भविष्यन्ति। स्पेस् सैन्स् इति उच्यते, अन्तरिक्षं प्रति सूचनाः प्रेष्यन्ते, ताः सूचनाः संस्कृत भाषया प्रेष्यन्ते चेत् तत्र कापि समस्या न भवति। अन्यथा भाइरल इति शब्दः आगतः अस्ति आङ्ग्लभाषया, अपरा भाषा यदि तत्र प्रयुज्यते तर्हि समस्या भवति इति वैज्ञानिकाः वदन्ति। अतः सङ्गणकयन्त्रं संस्कृतभाषा, तत्र संस्कृत तस्मिन् विषयेपि सुमहती गवेषणा प्रचलति। अस्माकं संस्कृत विद्यार्थिनां भविष्यत् उज्ज्वलमयमस्ति इति वयं वक्तुं शक्नुमः। यतोहि राष्ट्रस्य विविधेषु क्षेत्रेषु, समाजस्य विविधेषु क्षेत्रेषु संस्कृत विद्यार्थिनां कृते नियुक्ति अवसरः इदानीं परिकल्पितो अस्ति। एतद् दृष्ट्या वयं सर्वेपि तत्पराः भवेमः। अस्माकं तत्र योग्यतां तदनुकूलतया वयं सम्पादयेम। विशेषतः अस्माकम् आदर्श संस्कृत महाविद्यालय परिसरः सर्वथा कथं चलचञ्चलः भवेत्, अस्माकं छात्राः विविध शैक्षिक कार्यक्रमैः सह इतरेषु कार्यक्रमेषु अपि ते यथा सक्रियम् अंशग्रहणं कुर्युः, तदर्थं वयं प्रयत्नं कुर्मः।
केन्द्रीय संस्कृत विश्वविद्यालयस्य पदाधिकारिणां कृते विनिवेद्य इतोपि अधिकम् अर्थानुदानं कथं वयं प्राप्तुं शक्नुमः तदर्थमपि प्रयत्नं करिष्यामः। अस्मिन् अवसरे मम कृते किञ्चित् वक्तुं भवन्तः तत्र सुयोगं दत्तवन्तः इति भवतां सर्वेषां कृते हार्दं हार्दं कार्तज्ञं विज्ञापयामि। भगवतः श्री वेंकटेश्वरस्य चरणकमलतले अहोबिलमठीय संस्कृत आदर्श संस्कृत महाविद्यालयस्य इतोपि अधिका प्रगतिः भवतु इति सम्प्रार्थयन् विरमामि विस्तरात्। जयतु संस्कृतं, जयतु भारतं, जयतु संस्कृत सप्ताह महोत्सवः। धन्यवादाः पुनः पुनः। धन्यवादाः आचार्याः। इदानीम् अध्यक्षपादेभ्यः धन्यवादं वक्तुम् अहम् अनुरुन्धे कलाशाला पक्षतः डॉक्टर आर लक्ष्मीनरसिंह महाभागान् प्रणमामि। अस्माकं कलाशालायाः संस्कृतसप्ताह कार्यक्रमेऽस्मिन् प्रथमदिने तावत् उद्घाटनसत्रे समागत्य अस्माकम् अनुग्रहं कृतवन्तः डॉक्टर बी रामानुजन् महोदयः, तेषां कृते धन्यवादान् समर्पयामि। अनन्तरं सप्ताहं यावत् विविधकार्यक्रमाः अस्माभिः आयोजिताः। तदर्थं ये ये अध्यापकाः तत्र स्वकार्यनिर्वहणे समर्थाः कार्यं च कृतवन्तः, तेषां कृतेपि धन्यवादान् समर्पयामि। अनन्तरं समापनसत्रस्य पूर्वं तत्र योगा इति यः कार्यक्रमः आसीत्, तत्र योगा तङ्गराज् इति तैः छात्राणां कृते योगाभ्यासः कथं कर्तव्यः इति तत्र प्राक्टिकल् रूपेण तत्र यत् शिक्षितं तेषां कृतेपि धन्यवादान् समर्पयामि। इदानीं समापनसत्रे अस्मिन् अस्माकं प्रार्थनाम् अङ्गीकृत्य समागताः सन्ति तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य संस्कृत साहित्यशास्त्रस्य मर्मज्ञाः सत्यनारायणाचार्याः, तेषां कृते अत्र अस्माकं प्रार्थनाम् अङ्गीकृत्य समागत्य अस्माकम् अनुग्रहभाषणं कृतवद्भ्यः आचार्येभ्यः सत्यनारायणाचार्येभ्यः धन्यवादान् सर्वेषां पक्षतः समर्पयामि। एवं अस्य कार्यक्रमस्य सर्वविध सौकर्यं ये कृतवन्तः अस्माकं मालोलविद्यासमितेः तत्र कार्यसचिवाः टी के श्रीनिवास महोदयाः, तेषां कृते धन्यवादान् समर्पयामि। एवं प्रांशुपालानां तत्र उपस्थितानां सर्वेषाम् अध्यापकानाम् एवं छात्राणां च सर्वेषां पक्षतः संस्कृतसप्ताह कार्यक्रम पक्षतः सर्वेषां धन्यवादान् समर्पयामि। इदानीं मङ्गलाचरणेन सभायाः संस्कृत देशीयगीतम् इति अस्ति खलु, तत् वयम् इदानीं वदामः। सभायाः समाप्तिः भविष्यति। इदानीं वयं छात्राः अत्र सन्ति वा? द्रष्टुं पारयामः वा छात्रान्? सर्वे सन्ति। छात्राः सन्ति आचार्याः। एकवारं दर्शयन्तु, केमेरा दर्शयन्तु। अस्ति सर, केमेरा अस्ति आचार्याः। कलाशाला नाम्ना अस्ति सर। पश्यन्तु आचार्याः, इदानीं दृश्यते, सन्ति अत्र। आचार्याः दृश्यन्ते वा चित्राणि? इदानीं छात्राः सन्ति, इदानीं मया पिन् कृतं, सन्ति सर्वेपि सन्ति, परन्तु भवन्तः किञ्चित् लैपटॉप तत्रैव दर्शयन्ति चेत् द्रष्टुं शक्नुमः कथं ते सन्ति इति, के सन्ति इति। भवन्तः इदानीं द्रष्टुं न शक्नुवन्ति वा? ततः नैव एकनिमेषः, अहम् आगमिष्यामि। इदानीं दृश्यते, इदानीं पश्यामि आचार्याः, इदानीं न पश्यामि। इदानीं राष्ट्रगीतेन सभायाः समापनं कुर्मः आचार्याः। कुर्वन्तु।
गणमण्डित यदुवर लसिता राजति भारत माता गीति बोधक परात्पर गीता बोधक योगी जनाता रम्य सुरालय सरिता क्रीडेर्भव्य सुलालित झांगा अभिमत सिद्धा धन्या शुभ फल वृत्ति सुमान्या जियात भारत शोभा अनुदिन मंगलदायक दयया भारत माता जयता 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 निज जन गण ममता भारत माता जयता जयतु भागवतम जयतु संस्कृत धन्यवादाः आचार्याः। श्रीकान्त महोदयः प्राचार्यवर्याणां कृते उक्त्वा एकाडेमिक् कैलेंडर किमपि प्रस्तुतं चेत् रफ् भवतु नाम एकं तत्र प्रस्तुत्य प्रेषयन्तु। अस्मिन् शैक्षिकवर्षे